श्रीमद् शंकर भगवत्पाद विरचितं श्रीमद्भगवद्गीता भाष्यम् अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यम् आस्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रम् हृदयदौर्बल्यम् त्यक्तोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हार्वरसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्याद् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः। अत्र दृष्ट्वा तु पाण्डवानीकम् इति आरभ्य यावत् न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः इति एतद् अन्तः प्राणिनां शोकमोहादि संसारबीजभूत दोषोद्भवकारणप्रदर्शनार्थत्वेन व्याख्येयः ग्रन्थः। तथा हि अर्जुनेन राज्य गुरु पुत्र मित्र सुहृत् स्वजन संबंधि बान्धवेषु अहम् एतेषां मम एते इति एवं प्रत्ययनिमित्त स्नेहविच्छेदादि निमित्तौ आत्मनः शोकमोहौ प्रदर्शितौ कथं भीष्मम् अहं संख्ये इत्यादिना। शोकमोहाभ्यां हि अभिभूतविवेकविज्ञानः स्वत एव क्षत्रधर्मे युद्धे प्रवृत्तः अपि तस्माद् युद्धाद् उपरराम परधर्मं च भिक्षाजीवनादिकं कर्तुं प्रववृते। तथा च सर्वप्राणिनां शोकमोहादिदोषाविष्टचेतसां स्वभावत एव स्वधर्मपरित्यागः प्रतिषिद्धसेवा च स्यात्। स्वधर्मे प्रवृत्तानाम् अपि तेषां वाङ्मनःकायादीनां प्रवृत्तिः फलाभिसन्धिपूर्विकैव साहङ्कारा च भवति। तत्रैवं सति धर्माधर्मोपचयात् इष्टानिष्टजन्म सुख दुःखादिप्राप्तिलक्षणः संसारः अनुपरतो भवति। इत्यतः संसारबीजभूतौ शोकमोहौ
तयोश्च सर्वकर्मसन्न्यास पूर्वकात् आत्मज्ञानात् नान्यतो निवृत्तिरिति तद् उपपदि दिक्षुः सर्वलोकान् अनुग्रहार्थम् अर्जुनं निमित्तीकृत्य आह भगवान् वासुदेवः अशोच्यान् इत्यादि। अत्र केचिद् आहुः सर्वकर्म संन्यास पूर्वकाद् आत्मज्ञाननिष्ठा मात्राद् एव केवलात् कैवल्यं न प्राप्यत एव। किन्तर्हि अग्निहोत्रादि श्रौतस्मार्त कर्मसहितात् ज्ञानात् कैवल्यप्राप्तिरिति सर्वासु गीतासु निश्चितः अर्थ इति। ज्ञापकं च आहुः अस्य अर्थस्य अथ चेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि कर्मण्येवाधिकारस्ते कुरु कर्मैव तस्मात् त्वम् इत्यादि। हिंसादियुक्तत्वात् वैदिकं कर्म अधर्माय इति इयम् अपि आशंका न कार्या। कथं? क्षात्रं कर्म युद्धलक्षणं गुरु भ्रातृ पुत्रादि हिंसालक्षणम् अत्यन्तं क्रूरम् अपि स्वधर्म इति कृत्वा न अधर्माय। तत् अकरणे च ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि इति ब्रुवता यावज्जीवादि श्रुतिचोदितानां पश्वादिहिंसालक्षणानां च कर्मणां प्रागेव न अधर्मत्वम् इति सुनिश्चितम् उक्तं भवति इति। तत् असत् ज्ञानकर्मनिष्ठयोः विभागवचनाद् बुद्धिद्वयाश्रययोः अशोच्यान् इत्यादिना भगवता यावत् स्वधर्मम् अपि चावेक्ष्य इति एतद् अन्तेन ग्रन्थेन यत् परमार्थ आत्मतत्त्वनिरूपणं कृतं तत् सांख्यम्। तद्विषया बुद्धिः आत्मनो जन्मादि षड्विक्रिया भावाद् अकर्ता आत्मा इति प्रकरणार्थ निरूपणात् या जायते सा सांख्य बुद्धिः। सा येषां ज्ञानिनाम् उचिता भवति ते सांख्याः। एतस्या बुद्धेः जन्मनः प्राक् आत्मनो देहादि व्यतिरिक्तत्व कर्तृत्व भोक्तृत्वादि अपेक्षो धर्माधर्म विवेकपूर्वको मोक्ष साधन अनुष्ठान लक्षणो योगः। तद्विषया बुद्धिः योगबुद्धिः। सा येषां कर्मिणाम् उचिता भवति ते योगिनः। तथा च भगवता विभक्ते द्वे बुद्धि निर्दिष्टे एषा ते अभिहिता सांख्ये बुद्धिः योगे तु इमां शृणु इति। तयोश्च सांख्यबुद्ध्याश्रयां ज्ञानयोगेन निष्ठां सांख्यानां विभक्तां वक्ष्यति पुरा वेदात्मना मया प्रोक्ता इति। तथा च योगबुद्ध्याश्रयां कर्मयोगेन निष्ठां विभक्तां वक्ष्यति कर्मयोगेन योगिनाम् इति। एवं सांख्यबुद्धिं योगबुद्धिं च आश्रित्य द्वे निष्ठे विभक्ते भगवता एव उक्ते ज्ञानकर्मणोः कर्तृत्व अकर्तृत्व एकत्वानैकत्व बुद्ध्याश्रययोः युगपदेक पुरुषाश्रयत्वासंभवं पश्यता। यथा एतद् विभागवचनं तथैव दर्शितं शातपथीये ब्राह्मणे। एतमेव प्रव्राजिनो लोकम् इच्छन्तो ब्राह्मणाः प्रव्रजन्ति इति। सर्वकर्मसन्न्यासं विधाय तच्छेषेण किं प्रजया करिष्यामो येषां नोऽयमात्मायं लोकः इति। तत्र च प्राक् दारपरिग्रहात् पुरुषः आत्मा प्राकृतो धर्मजिज्ञासोत्तरकालं लोकत्रयसाधनं पुत्रं द्विप्रकारं च वित्तं मानुषं दैवं च। तत्र मानुषं कर्मरूपं पितृलोकप्राप्तिसाधनं विद्यां च
दैवं वित्तं देवलोकप्राप्तिसाधनं सोकामयत इति अविद्याकामवत एव सर्वाणि कर्माणि श्रौतादीनि दर्शितानि। तेभ्यः व्युत्थाय प्रव्रजन्ति इति व्युत्थानम् आत्मानम् एव लोकम् इच्छतः अकामस्य विहितम्। तद् एतद्विभागवचनम् उपपन्नं स्याद् यदि श्रौतकर्मज्ञानयोः समुच्चयः अभिप्रेतः स्याद् भगवतः। न च अर्जुनस्य प्रश्न उपपन्नो भवति जायसी चेत् कर्मणस्ते इत्यादिः। एकपुरुष अनुष्ठेयत्वासंभवं बुद्धिकर्मणोः भगवता पूर्वम् अनुक्तं कथम् अर्जुनः अश्रुतं बुद्धेश्च कर्मणो जायस्त्वं भगवती अध्यारोपयेन मृषैव जायसी चेत् कर्मणस्ते मता बुद्धिः इति। किंच यदि बुद्धिकर्मणोः सर्वेषां समुच्चय उक्तः स्यात् अर्जुनस्य अपि स उक्त एव इति यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम् इति कथम् उभयोः उपदेशे सति अन्यतरविषय एव प्रश्नः स्यात्। न हि पित्तप्रशमनार्थिनः वैद्येन मधुरं शीतलं च भोक्तव्यम् इति उपदिष्टे तयोः अन्यतरत् पित्तप्रशमन कारणं ब्रूहि इति प्रश्नः संभवति। अथ अर्जुनस्य भगवत् उक्तवचनार्थ विवेकानवधारणनिमित्तः प्रश्नः कल्प्येत। तथापि भगवता प्रश्नानुरूपं प्रतिवचनं देयम्। मया बुद्धिकर्मणोः समुच्चय उक्तः किम् अर्थम् इत्थं त्वं भ्रान्तः असि इति। न तु पुनः प्रतिवचनम् अननुरूपम् पृष्टाद् अन्यत् एव द्वे निष्ठे मया पुरा प्रोक्ते इति वक्तुं युक्तम्। नापि स्मार्तेनैव कर्मणा बुद्धेः समुच्चये अभिप्रेते विभागवचनादि सर्वम् उपपन्नम्। किंच क्षत्रियस्य युद्धं स्मार्तं कर्म स्वधर्म इति जानतः तत् किं कर्मणि घोरे मां नियोजयसि इति उपालम्भः अनुपपन्नः। तस्मात् गीताशास्त्रे ईषन्मात्रेण अपि श्रौतेन स्मार्तेन वा कर्मणा आत्मज्ञानस्य समुच्चयो न केनचिद् दर्शयितुं शक्यः। यस्य तु अज्ञानात् रागादिदोषतो वा कर्मणि प्रवृत्तस्य यज्ञेन दानेन तपसा वा विशुद्धसत्त्वस्य ज्ञानम् उत्पन्नं परमार्थतत्त्वविषयम् एकम् एव इदं सर्वं ब्रह्म अकर्तृ च इति। तस्य कर्मणि कर्मप्रयोजने च निवृत्ते अपि लोकसंग्रहार्थं यत्नपूर्वं यथा प्रवृत्तिः तथैव प्रवृत्तस्य यत् प्रवृत्तिरूपं दृश्यते न तत्कर्म येन बुद्धेः समुच्चयः स्यात्। यथा भगवतो वासुदेवस्य क्षत्रधर्मचेष्टितं न ज्ञानेन समुच्चीयते पुरुषार्थसिद्धये तद्वत् तत्फलाभिसन्धि अहङ्काराभावस्य तुल्यत्वाद् विदुषः। तत्त्ववित् नाहं करोमि इति मन्यते न च तत्फलम् अभिसन्धत्ते। यथा च स्वर्गादिकामार्थिनः अग्निहोत्रादि कर्मलक्षण धर्मानुष्ठानाय आहिताग्नेः काम्ये एव अग्निहोत्रादौ प्रवृत्तस्य सामिकृते विनष्टे अपि कामे तदेव अग्निहोत्रादि अनुतिष्ठतः अपि न तत्काम्यम् अग्निहोत्रादि भवति। तथा च दर्शयति भगवान् कुर्वन्नपि न लिप्यते न करोति न लिप्यते इति तत्र तत्र। यच्च पूर्वैः पूर्वतरं कृतं कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः इति तत्तु प्रविभज्य विज्ञेयम्। तत्कथम्? यदि तावत् पूर्वे जनकादयः तत्त्वविदः अपि प्रवृत्तकर्माणः स्युः ते लोकसंग्रहार्थं
गुणागुणेषु वर्तन्ते इति ज्ञानेन एव संसिद्धिम् आस्थिताः। कर्मसन्न्यासे प्राप्ते अपि कर्मणा सह एव संसिद्धिम् आस्थिताः, न कर्मसन्न्यासं कृतवन्त इत्यर्थः। अथ न ते तत्त्वविदः ईश्वरसमर्पितेन कर्मणा साधनभूतेन संसिद्धिं सत्त्वशुद्धिं ज्ञानोत्पत्तिलक्षणां वा संसिद्धिम् आस्थिता जनकादय इति व्याख्येयम्। एतमेव अर्थं वक्ष्यति भगवान् सत्त्वशुद्धये कर्म कुर्वन्ति इति। स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः इत्युक्त्वा सिद्धिं प्राप्तस्य पुनर्ज्ञाननिष्ठां वक्ष्यति सिद्धिं प्राप्तो यथा ब्रह्म इत्यादिना। तस्मात् गीताशास्त्रे केवलादेव तत्त्वज्ञानान् मोक्षप्राप्तिः न कर्मसमुच्चितात् इति निश्चितोऽर्थः। यथा च अयम् अर्थः तथा प्रकरणशो विभज्य तत्र तत्र दर्शयिष्यामः। तत्रैवं धर्मसम्मूढचेतसो मिथ्याज्ञानवतो महती शोकसागरे निमग्नस्य अर्जुनस्य अन्यत्र आत्मज्ञानाद् उद्धरणम् अपश्यन् भगवान् वासुदेवः ततः कृपया अर्जुनम् उद्दिधारयिषुः आत्मज्ञानाय अवतारयन् आह। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः। अशोच्यान् इत्यादि। न शोच्या अशोच्याः भीष्म द्रोणादयः सद्वृत्तत्वात् परमार्थस्वरूपेण च नित्यत्वात् तान् अशोच्यान् अन्वशोचः अनुशोचितवान् असि। ते म्रियन्ते मन्निमित्तम् अहं तैः विना भूतः किं करिष्यामि राज्यसुखादिना इति। त्वं प्रज्ञावतां बुद्धिमतां वादांश्च वचनानि च भाषसे। तत् एतद् मौढ्यं पाण्डित्यं च विरुद्धम् आत्मने दर्शयसि उन्मत्त इव इति अभिप्रायः। यस्माद् गतासून् गतप्राणान् मृतान् अगतासून् अगतप्राणान् जीवतः च न अनुशोचन्ति पंडिताः आत्मज्ञाः। पंडा आत्मविक्षया बुद्धिः येषां ते हि पंडिताः। पाण्डित्यां निर्विद्य इति श्रुतेः। परमार्थः तु तान् नित्यान् अशोच्यान् अनुशोचसि अतो मूढः असि इति अभिप्रायः। कुतस्ते अशोच्याः यतो नित्याः कथम्? न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। न तु एव जातु कदाचित् अहं नासं किन्तु आसम् एव। अतीतेषु देहोत्पत्तिविनाशेषु घटादिषु वियद् इव नित्य एव अहम् आसम् इति अभिप्रायः। तथा न त्वं न आसीः किन्तु आसीरेव। तथा न इमे जनाधिपाः न आसन् किन्तु आसन्नेव। तथा न च एव न भविष्यामः किन्तु भविष्याम एव। सर्वे वयम् अतः अस्मात् देहविनाशात् परम् उत्तरकाले अपि त्रिषु अपि कालेषु नित्या आत्मस्वरूपेण इति अर्थः। देहभेदानुवृत्त्या बहुवचनम् नात्मभेदाभिप्रायेण। तत्र कथम् इव नित्य आत्मा इति दृष्टान्तम् आह। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। देहः अस्य अस्ति इति देही तस्य देहिनः देहवतः आत्मनः अस्मिन् वर्तमाने देहे यथा येन प्रकारेण
कौमारं कुमारभावो बाल्यावस्था, यौवनं यूनो भावो मध्यमावस्था, जरा वयोहानिः जीर्णावस्था इति एताः तिस्रः अवस्थाः अन्योन्यविलक्षणाः। तासां प्रथम अवस्थानाशे न नाशः, द्वितीय अवस्थोपजने न उपजन आत्मनः, किन्तर्हि अविक्रियस्यैव द्वितीय तृतीयावस्था प्राप्तिः आत्मनो दृष्टा। तथा तद्वदेव देहात् अन्यो देहो देहान्तरम्, तस्य प्राप्तिः देहान्तर प्राप्तिः अविक्रियस्य एव आत्मनः इति अर्थः। धीरो धीमान् तत्र एवं सति न मुह्यति, न मोहम् आपद्यते। यद्यपि आत्मविनाशनिमित्तो मोहो न संभवति, नित्य आत्मा इति विजानतः, तथापि शीतोष्ण सुखदुःख प्राप्ति निमित्तो मोहो लौकिको दृश्यते। सुख वियोग निमित्तो मोहः, दुःख संयोग निमित्तश्च शोकः। इति एतद् अर्जुनस्य वचनम् आशंक्य भगवान् आह, मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः, आगमापायिनो नित्याः तांस्तितिक्षस्व भारत। मात्राः आभिः मीयन्ते शब्दादय इति श्रोत्रादीनि इन्द्रियाणि। मात्राणां स्पर्शाः शब्दादिभिः संयोगाः। ते शीतोष्णसुखदुःखदाः शीतम् उष्णं सुखं दुःखं च प्रयच्छन्ति इति। अथवा स्पृश्यन्त इति स्पर्शाः विषयाः शब्दादयः। मात्राश्च स्पर्शाश्च शीतोष्णसुखदुःखदाः। शीतं कदाचित् सुखं कदाचित् दुःखं, तथा उष्णम् अपि अनियतस्वरूपम्। सुखदुःखे पुनः नियतरूपे यतो न व्यभिचरतः, अतः ताभ्यां पृथक् शीतोष्णयोः ग्रहणम्। यस्मात् ते मात्रास्पर्शादयः आगमापायिनः आगम अपायशीलाः तस्मात् अनित्याः। अतः तान् शीतोष्णादीन् तितिक्षस्व प्रसहस्व। तेषु हर्षं विषादं वा मा कार्षीः इति अर्थः। शीतोष्णादीन् सहतः किं स्यात् इति शृणु। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ, समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। यं हि पुरुषं समे सुखदुःखे दुःखसुखे यस्य तं समदुःखसुखं सुखदुःखप्राप्तौ हर्षविषादरहितं धीरं धीमन्तं न व्यथयन्ति न चालयन्ति नित्य आत्मदर्शनात् एते यथोक्ताः शीतोष्णादयः। सः नित्य आत्मस्वरूपदर्शननिष्ठः द्वन्द्वसहिष्णुः अमृतत्वाय अमृतभावाय मोक्षाय इति अर्थः कल्पते समर्थो भवति। इतश्च शोकमोहौ अकृत्वा शीतोष्णादिसहनं युक्तं, यस्मात् नासतो विद्यते भावो नाभावो विद्यते सतः, उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः। न असतः अविद्यमानस्य शीतोष्णादेः सकारणस्य न विद्यते न अस्ति भावः भवनम् अस्तिता। न हि शीतोष्णादि सकारणं प्रमाणैः निरूप्यमाणं वस्तु सद्भवति। विकारो हि सः विकारश्च व्यभिचरति। यथा घटादिसंस्थानं चक्षुषा निरूप्यमाणं मृद्व्यतिरेकेण अनुपलब्धेरसत्, तथा सर्वो विकारः कारणव्यतिरेकेण अनुपलब्धेः असन्। जन्म प्रध्वंसाभ्यां प्राग् ऊर्ध्वं च अनुपलब्धेः कार्यस्य घटादेः मृदादिकारणस्य च तत्कारणव्यतिरेकेण अनुपलब्धेः असत्वम्।
तत् असत्वे सर्वाभाव प्रसंग इति चेत् न। सर्वत्र बुद्धिद्वयोपलब्धेः सद्बुद्धिः असद्बुद्धिः इति। यद्विषया बुद्धिः न व्यभिचरति तत् सत्, यद्विषया व्यभिचरति तद् असत् इति। सद् असद् विभागे बुद्धितन्त्रे स्थिते सर्वत्र द्वे बुद्धि सर्वैः उपलभ्येते समानाधिकरणे न नीलोत्पलवत् सन् घटः सन् पटः सन् हस्ती इति। एवं सर्वत्र तयोः बुद्ध्योः घटादिबुद्धिः व्यभिचरति तथा च दर्शितं न तु सद्बुद्धिः। तस्माद् घटादिबुद्धिविषयः असन् व्यभिचारात् न तु सद्बुद्धिविषयः अव्यभिचारात्। घटे विनष्टे घटबुद्धौ व्यभिचरन्त्यां सद्बुद्धिरपि व्यभिचरति इति चेत् न। पटादौ अपि सद्बुद्धिदर्शनात् विशेषणं विषया एव सा सद्बुद्धिः। सद्बुद्धिवत् घटबुद्धिः अपि घटान्तरे दृश्यत इति चेत् न। पटादौ अदर्शनात्। सद्बुद्धिः अपि नष्टे घटे न दृश्यत इति चेत् न। विशेष्याभावात्। सद्बुद्धिः विशेषण विषया सती विशेष्य अभावे विशेषण अनुपपत्तौ किं विषया स्यात्, न तु पुनः सद्बुद्धेः विषय अभावात्। एकाधिकरणत्वं घटादिविशेष्याभावे न युक्तम् इति चेत् न। इदम् उदकम् इति मरीच्यादौ अन्यतराभावे अपि सामानाधिकरण्यदर्शनात्। तस्माद् देहादेहे द्वन्द्वस्य च सकारणस्य असतो न विद्यते भाव इति। तथा सतश्च आत्मनः अभावः अविद्यमानता न विद्यते सर्वत्र अव्यभिचारात् इति अवोचाम। एवं आत्मानात्मनोः सद् असतोः उभयोः अपि दृष्टः उपलब्धः अन्तः निर्णयः सत् सदैव असत् असत् एव इति तु अनयोः यथोक्तयोः तत्त्वदर्शिभिः। तत् इति सर्वनाम सर्वं च ब्रह्म तस्य नाम तत् इति। तद्भावः तत्त्वं ब्रह्मणो यातात्म्यम्। तत् द्रष्टुं शीलं येषां ते तत्त्वदर्शिनः तैः तत्त्वदर्शिभिः। त्वम् अपि तत्त्वदर्शिनां दृष्टिम् आश्रित्य शोकं मोहं च हित्वा शीतोष्णादीनि नियत अनियतरूपाणि द्वन्द्वानि विकारः अयम् असन् एव मरीचिजलवन् मिथ्या अवभासते इति मनसि निश्चित्य तितिक्षस्व इति अभिप्रायः। किं पुनस्तत् यत् सदैव सर्वदा इति उच्यते। अविनाशितु तद्विद्धि येन सर्वम् इदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुम् अर्हति। अविनाशि न विनष्टुं शीलं यस्य इति तु शब्दः असतः विशेषणार्थः। तत् विद्धि विजानीहि किं येन सर्वम् इदं जगत् ततं व्याप्तं सत् आख्येन ब्रह्मणा साकाशम् आकाशेन इव घटादयः विनाशम् अदर्शनम् अभावम् अव्ययस्य न व्येति उपचयापचयौ न याति इति अव्ययम् तस्य अव्ययस्य। न एतत् सत् आख्यं ब्रह्म स्वेन रूपेण व्येति व्यभिचरति निरवयवत्वात् देहादिवत्। न अपि आत्मीयेन आत्मीय अभावात्। यथा देवदत्तो धनहान्या वेति न तु एवं ब्रह्म व्येति। अतः अव्ययस्य अस्य ब्रह्मणः विनाशं न कश्चित् कर्तुम् अर्हति। न कश्चित् आत्मानं विनाशयितुं शक्नोति ईश्वरः अपि। आत्मा हि ब्रह्म स्वात्मने च क्रियाविरोधात्। किं पुनः तद् असत्
यः स्वात्मसत्तां व्यभिचरति इति उच्यते। अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत। अन्तः विनाशः विद्यते येषां ते अन्तवन्तः। यथा मृगतृष्णिकादौ सद्बुद्धिः अनुवृत्ता प्रमाणनिरूपणान्ते विच्छिद्यते स तस्य अन्तः। तथा इमे देहाः स्वप्नमायादेहादिवच्च अन्तवन्तः नित्यस्य शरीरिणः शरीरवतः अनाशिनः अप्रमेयस्य आत्मनः अन्तवन्त इति उक्ताः विवेकिभिः इति अर्थः। नित्यस्य अनाशिनः इति न पुनरुक्तम्। नित्यत्वस्य द्विविधत्वात् लोके नाशस्य च। यथा देहो भस्मीभूतः अदर्शनं गतः नष्ट उच्यते, विद्यमानः अपि यथा अन्यथा परिणतो व्याधादियुक्तो जातो नष्ट उच्यते। तत्र नित्यस्य अनाशिनः इति द्विविधेन अपि नाशेन असम्बन्धः अस्ति इति अर्थः। अन्यथा पृथिव्यादिवद् अपि नित्यत्वं स्यात् आत्मनः, तत् मा भूद् इति नित्यस्य अनाशिनः इत्याह। अप्रमेयस्य न प्रमेयस्य प्रत्यक्षादिप्रमाणैः अपरिच्छेद्यस्य इति अर्थः। ननु आगमेन आत्मा परिच्छिद्यते प्रत्यक्षादिना च पूर्वम् न। आत्मनः स्वतः सिद्ध्यत्वात्। सिद्धेः आत्मने प्रमातरि प्रमित्सोः प्रमाणान्वेषणा भवति। न हि पूर्वम् इत्थम् अहम् इति आत्मानम् अप्रमाय पश्चात् प्रमेयपरिच्छेदाय प्रवर्तते। न हि आत्मा नाम कस्यचित् अप्रसिद्धो भवति। शास्त्रं तु अन्त्यं प्रमाणम् अतद्धर्मादि आरोपणमात्रनिवर्तकत्वेन प्रमाणत्वम् आत्मनः प्रतिपद्यते, न तु अज्ञातार्थज्ञापकत्वेन। तथा च श्रुतिः यत् साक्षाद् अपरोक्षाद् ब्रह्म य आत्मा सर्वान्तरः इति। यस्माद् एवं नित्यः अविक्रियश्च आत्मा तस्माद् युध्यस्व, युद्धात् उपरमं मा कार्षीः इति अर्थः। न हि अत्र युद्धकर्तव्यता विधीयते। युद्धप्रवृत्त एव हि असौ शोकमोहप्रतिबद्धः तूष्णीम् आस्ते। अतः तस्य प्रतिबन्धापनयनमात्रं भगवता क्रियते। तस्मात् युद्धस्व इति अनुवादमात्रं न विधिः। शोकमोहादिसंसारकारणनिवृत्त्यर्थं गीताशास्त्रं न प्रवर्तकम् इति एतस्य अर्थस्य साक्षिभूते रुचौ आननाय भगवान्। यत्तु मन्यसे युद्धे भीष्मादयो मया हन्यन्ते अहमेव तेषां हन्ता इति एषा बुद्धिः मृषैव ते। कथम्? य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। य एनं प्रकृतं देहिनं वेत्ति विजानाति हन्तारं हननक्रियायाः कर्तारं यः च एनं अन्यो मन्यते हतं देहहननेन हतः अहम् इति हननक्रियायाः कूर्मभूतं तौ उभौ न विजानीतः न ज्ञातवन्तौ अविवेकेन आत्मानम्। हन्ता अहम् हतः अस्मि अहम् इति देहहननेन आत्मानम् अहं प्रत्यय विषयं यौ विजानीतः तौ आत्मस्वरूप अनभिज्ञौ इति अर्थः। यस्मात् न अयम् आत्मा हन्ति न हननक्रियायाः कर्ता भवति न च हन्यते न च कर्म भवति इत्यर्थः अविक्रियत्वात्। कथम् अविक्रय आत्मा इति द्वितीयो मन्त्रः।
न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न जायते न उत्पद्यते जनिलक्षणा वस्तुविक्रिया न आत्मनो विद्यते इति अर्थः तथा न म्रियते वा शब्दः च अर्थे न म्रियते च इति अन्त्या विनाशलक्षणा विक्रिया प्रतिषिध्यते कदाचित् शब्दः सर्वविक्रिया प्रतिषेधैः सम्बध्यते न कदाचित् जायते न कदाचित् म्रियते इत्येवम् यस्मात् अयम् आत्मा भूत्वा भवनक्रियाम् अनुभूय पश्चात् अभविता अभावं गन्ता न भूयः पुनः तस्मात् न म्रियते यो हि भूत्वा न भविता स म्रियत इति उच्यते लोके वा शब्दात् न शब्दाच्च अयम् आत्मा अभूत्वा वा भविता देहवत् न भूयः तस्मात् न जायते यो हि अभूत्वा भविता स जायत इति उच्यते न एव आत्मा अतो न जायते यस्माद् एवं तस्मात् अजः यस्मात् न म्रियते तस्मात् नित्यश्च यद्यपि आद्यन्तयोः विक्रिययोः प्रतिषेधे सर्वा विक्रियाः प्रतिषिद्धा भवन्ति तथापि मध्यभाविनेनां विक्रियाणां स्वशब्दैरेव प्रतिषेधः कर्तव्यः अनुक्तानाम् अपि यौवनादि समस्त विक्रियाणां प्रतिषेधो यथा स्यात् इति आह शाश्वत इत्यादिना शाश्वत इति अपक्षयलक्षणा विक्रिया प्रतिषिध्यते शश्वद्भवः शाश्वतः न अपक्षीयते स्वरूपेण निरवयवत्वात् न अपि गुणक्षयेण अपक्षयः निर्गुणत्वात् अपक्षय विपरीतापि वृद्धिलक्षणा विक्रिया प्रतिषिध्यते पुराण इति यो हि अवयव अगमेन उपचीयते स वर्धते अभिनव इति च उच्यते अयन्तु आत्मा निरवयवत्वात् पुरापि नव एवेति पुराणः न वर्धते इत्यर्थः तथा न हन्यते हन्ति हि अत्र विपरिणाम अर्थे द्रष्टव्यः अपुनरुक्ततायै न विपरिणम्यते इत्यर्थः हन्यमाने विपरिणम्यमाने अपि शरीरे अस्मिन् मंत्रे षड्भावविकारा लौकिक वस्तु विक्रिया आत्मने प्रतिषिध्यन्ते सर्वप्रकार विक्रिया रहित आत्मा इति वाक्यार्थः यस्माद् एवं तस्मात् उभौ तौ न विजानीतः इति पूर्वेण मंत्रेण अस्य संबंधः य एनं वेत्ति हन्तारम् इति अनेन मंत्रेण हननक्रियायाः कर्ता कर्म च न भवति इति प्रतिज्ञाय न जायते इति अनेन अविक्रियत्वं हेतुम् उक्त्वा प्रतिज्ञानार्थम् उपसंवरति वेदा विनाशनं नित्यं य एनम् अजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वेद विजानाति अविनाशनम् अन्त्यभाव विकार रहितं नित्यं विपरिणाम रहितं यो वेद इति संबंधः एनं पूर्वेण मंत्रेण उक्तलक्षणम् अजं जन्मरहितं अव्ययम् अपक्षयरहितं कथं केन प्रकारेण सः विद्वान् पुरुषः अधिकृतः हन्ति हननक्रियां करोति कथं वा घातयति हन्तारं प्रयोजयति न कथंचित् कंचित् हन्ति न कथंचित् कंचित् घातयति इति उभयत्र आक्षेप एव अर्थः प्रश्नार्थ असंभवात्
हेत्वर्थस्य च अविक्रियत्वस्य तुल्यत्वात् विदुषः सर्वकर्म प्रतिषेध एव प्रकरणार्थः अभिप्रेतो भगवता। हन्तेस्तु आक्षेपः उदाहरणार्थत्वेन कथितः। विदुषः कं कर्मासंभवहेतुविशेषं पश्यन् कर्माणि अक्षिपति भगवान् कथं स पुरुषः इति। ननु उक्त एव आत्मनः अविक्रियत्वं सर्वकर्मासंभवकारणविशेषः सत्यमुक्तः, न तु सः कारणविशेषः। अन्यत्वात् विदुषः अविक्रियाद् आत्मनः। न हि अविक्रियं स्थाणुं विदितवतः कर्म न संभवति इति चेत् न विदुषः आत्मत्वात् न देहादिसंघातस्य विद्वत्ता। अतः पारिशेष्यात् असंवतः आत्मा विद्वान् अविक्रियः इति तस्य विदुषः कर्मासंभवात् आक्षेपो युक्तः कथं स पुरुषः इति। यथा बुद्ध्यादि आवृतस्य शब्दाद्यर्थस्य अविक्रिय एव सन् बुद्धिवृत्य विवेकविज्ञानेन अविद्यया उपलब्धा आत्मा कल्पते, एवं एव आत्मानात्मविवेकज्ञानेन बुद्धिवृत्त्या विद्यया असत्यरूपयैव परमार्थतः अविक्रिय एव आत्मा विद्वान् उच्यते। विदुषः कर्मासंभववचनात् यानि कर्माणि शास्त्रेण विधीयन्ते तानि अविदुषो विहितानि इति भगवतो निश्चयः अवगम्यते। ननु विद्यापि अविदुष एव विधीयते। विदित विद्यस्य पिष्टपेषणवत् विद्याविधान अनर्थक्यात्। तत्र अविदुषः कर्माणि विधीयन्ते न विदुषः इति विशेषो न उपपद्यते इति चेत् न अनुष्ठेयस्य भावाभाव विशेषोपपत्तेः। अग्निहोत्रादि विधि अर्थज्ञानोत्तर कालम अग्निहोत्रादि कर्म अनेक साधन उपसंहार पूर्वकम अनुष्ठेयम कर्ता अहम मम कर्तव्यम इत्येवं प्रकार विज्ञानवतः अविदुषः यथा अनुष्ठेयम भवति न तु तथा न जायते इत्यादि आत्मस्वरूप विधि अर्थज्ञानोत्तर काल भावी किंचित अनुष्ठेयं भवति। किंतु नाहं कर्ता नाहं भोक्ता इत्यादि आत्मैकत्वा कर्तृत्वादि विषयज्ञानात् नान्यत् उत्पद्यते इति एष विशेष उपपद्यते। यः पुनः कर्ता अहम् इति वेत्ति आत्मानं तस्य मम इदं कर्तव्यम् इति अवश्यं भाविनी बुद्धिः स्यात्। तत् अपेक्षया सः अधिक्रियते इति तं प्रति कर्माणि संभवन्ति। स च अविद्वान् उभौ तौ न विजानीतः इति वचनात् विशेषतस्य च विदुषः कर्माक्षेपवचनाच्च कथं स पुरुषः इति। तस्मात् विशेषतस्य अविक्रियात्मदर्शिनः विदुषः मुमुक्षोश्च सर्वकर्मसन्न्यासे एव अधिकारः। अत एव भगवान् नारायणः सांख्यान् विदुषः अविदुषः च कर्मिणः प्रविभज्य द्वे निष्ठे ग्राहयति। ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम् इति। तथा च पुत्राय आह भगवान् व्यासः द्वाविमावथ पन्थानौ इत्यादि। तथा च क्रियापथश्चैव पुरस्तात् पश्चात् सन्न्यासः च इति। एतमेव विभागं पुनः पुनर्दर्शयिष्यति भगवान्। अतत्त्ववित् अहङ्कारविमूढात्मा कर्ताहमिति मन्यते, तत्त्ववित्तु नाहं करोमि इति। तथा च सर्वकर्माणि मनसा सन्न्यस्य आस्ते इति इत्यादि। तत्र केचित् पंडितं मन्या वदन्ति जन्मादि षड्भाव विक्रिया रहितः अविक्रियः अकर्ता एकः अहम् आत्मा इति न कस्यचित् ज्ञानम् उत्पद्यते।
यस्मिन् सति सर्वकर्मसन्न्यासः उपदिश्यते इति। तन्न न जायते इत्यादि शास्त्रोपदेशानर्थक्यस् प्रसंगात्। यथा च शास्त्रोपदेशसामर्थ्यात् धर्माधर्मास्तित्वविज्ञानं कर्तुश्च देहान्तरसम्बन्धविज्ञानम् उत्पद्यते, तथा शास्त्रात् तस्यैव आत्मनः अविक्रियत्वा कर्तृत्वैकत्वादिविज्ञानं कस्मात् न उत्पद्यते इति प्रष्टव्याः ते। करणागोचरत्वात् इति चेत् न, मनसा एव अनुद्रष्टव्यम् इति श्रुतेः। शास्त्र आचार्य उपदेश शमदमादि संस्कृतं मनः आत्मदर्शने करणम्। तथा च तत् अधिगमाय अनुमाने आगमे च मति आगमे च सति ज्ञानं न उत्पद्यत इति साहसं मात्रम् एतत्। ज्ञानं च उत्पद्यमानं तद्विपरीतम् अज्ञानम् अवश्यं बाधते इति अभ्युपगन्तव्यम्। तच्च अज्ञानं दर्शितं हन्ता अहं हतः अस्मि इति उभौ तौ न विजानीतः इति। अत्र च आत्मनः हननक्रियायाः कर्तृत्वं कर्मत्वं हेतुकर्तृत्वं च अज्ञानकृतं दर्शितम्। तच्च सर्वक्रियासु अपि समानं कर्तृत्वादेः अविद्याकृतत्वम् अविक्रियत्वात् आत्मनः। विक्रियावान् हि कर्ता आत्मनः कर्मभूतम् अन्यं प्रयोजयति कुरु इति। तदेतत् अविशेषेण विदुषः सर्वक्रियासु कर्तृत्वं हेतुकर्तृत्वं च प्रतिषेधति। भगवान् वासुदेवः विदुषः कर्माधिकाराभाव प्रदर्शनार्थं वेदाविनाशनं कथं स पुरुषः इत्यादिना। क्व पुनः विदुषः अधिकार इति एतद् उक्तं पूर्वम् एव ज्ञानयोगेन सांख्यानाम् इति। तथा च सर्वकर्मसन्न्यासं वक्ष्यति सर्वकर्माणि मनसा इत्यादिना। ननु मनसा इति वचनात् न वाचिकानां कायिकानां च सन्न्यासः इति चेत् न, सर्वकर्माणि इति विशेषितत्वात्। मानसानाम् एव सर्वकर्मणाम् इति चेत् न, मनोव्यापारपूर्वकत्वाद् वाक्कायव्यापाराणां मनोव्यापाराभावे तद् अनुपपत्तेः। शास्त्रीयाणां वाक्कायकर्मणां कारणानि मानसानि कर्माणि वर्जयित्वा अन्यानि सर्वकर्माणि मनसा सन्न्यस्येद् इति चेत् न, नैव कुर्वन् न कारयन् इति विशेषणात्। सर्वकर्मसन्न्यासः अयं भगवता उक्तः मरिष्यतः न जीवतः इति चेत् न, नवद्वारे पुरे देही आस्ते इति विशेषण अनुपपत्तेः। न हि सर्वकर्मसन्न्यासेन मृतस्य तद्देहे आसनं संभवति। अकुर्वतः अकारयतः च देहे सन्न्यस्य इति सम्बन्धः न देहे आस्ते इति चेत् न, सर्वत्र आत्मनः अविक्रियत्वावधारणात् आसनक्रियायाश्च अधिकरणापेक्षत्वात् तद् अनपेक्षत्वाच्च सन्न्यासस्य। सम्पूर्वस्तु न्यासशब्दः अत्र त्यागार्थः न निक्षेपार्थः। तस्मात् गीताशास्त्रे आत्मज्ञानवतः सन्न्यासे एव अधिकारः, न कर्मणि इति तत्र तत्र उपरिष्टात् आत्मज्ञानप्रकरणे दर्शयिष्यामः। प्रकृतं तु वक्ष्यामः। तत्र आत्मनः अविनाशित्वं प्रतिज्ञातं। तत् किम् एवेति उच्यते। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि, तथा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि।
वासांसि वस्त्राणि जीर्णानि दुर्बलतां गतानि यथा लोके विहाय परित्यज्य नवानि अभिनवानि गृह्णाति उपादत्ते नरः पुरुषः अपराणि अन्यानि तथा तद्वद् एव शरीराणि विहाय जीर्णानि अन्यानि संयाति संगच्छति नवानि देही आत्मा पुरुषवत् अविक्रिय एव इत्यर्थः। कस्मात् अविक्रिय एव इति आह। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। एनं प्रकृतं देहिनं न छिन्दन्ति शस्त्राणि निरवयवत्वात् न अवयव विभागं कुर्वन्ति शस्त्राणि अस्यादीनि तथा न एनं दहति पावकः अग्निरपि न भस्मीकरोति तथा न च एनं क्लेदयन्ति आपः अपां हि सावयवस्य वस्तुनः आर्द्रीभावकरणेन अवयवविश्लेषापादने सामर्थ्यम् तत् न निरवयवे आत्मने संभवति तथा स्नेहवत् द्रव्यं स्नेहशोषणेन नाशयति वायुः एनं तु आत्मानं न शोषयति मारुतः अपि यतः एवं तस्मात् अच्छेद्योऽयम् अदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः। यस्मात् अन्योन्यनाशहेतुभूतानि एनम् आत्मानं नाशयितुं न उत्सहन्ते अस्यादीनि तस्मात् नित्यः नित्यत्वात् सर्वगतः सर्वगतत्वात् स्थाणुः इव स्थिर इति एतत् स्थिरत्वात् अचलः अयम् आत्मा अतः सनातनः चिरन्तनः न कारणात् कुतश्चित् निष्पन्नः अभिनव इति अर्थः। न एतेषां श्लोकानां पौनरुक्त्यं चोदनीयं यतः एकेनैव श्लोकेन आत्मनः नित्यत्वम् अविक्रियत्वं च उक्तं न जायते म्रियते वा इत्यादिना। तत्र यदेव आत्मविषयं किञ्चित् उच्यते तत् एतस्मात् श्लोकार्थात् न अतिरिच्यते। किञ्चित् शब्दतः पुनरुक्तं किञ्चित् अर्थतः इति। दुर्बोधत्वात् आत्मवस्तुनः पुनः पुनः प्रसंगम् आपाद्य शब्दान्तरेण तदेव वस्तु निरूपयति भगवान् वासुदेवः कथं नु नाम संसारिणाम् असंसारित्व बुद्धिगोचरताम् आपन्नं सत् अव्यक्तं तत्त्वं संसार निवृत्तये स्यात् इति। किंच अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुम् अर्हसि। सर्वकरणाविषयत्वात् न व्यज्यत इति अव्यक्तः अयम् आत्मा अतएव अचिन्त्यः अयम् यद्धि इन्द्रियगोचरः तत् चिन्ताविषयत्वम् आपद्यते। अयम् त्वात्मा अनिन्द्रियगोचरत्वात् अचिन्त्यः अतएव अविकार्यः यथा क्षीरं दध्यातञ्चनादिना विकारी न तथा अयम् आत्मा निरवयवत्वाच्च अविक्रियः न हि निरवयवं किञ्चित् विक्रियात्मकं दृष्टम् अविक्रियत्वात् अविकार्यः अयम् आत्मा उच्यते। तस्मात् एवं यथोक्तप्रकारेण एनम् आत्मानं विदित्वा त्वं न अनुशोचितुम् अर्हसि हन्त अहम् एषां मया एते हन्यन्त इति। आत्मनः अनित्यत्वम् अभ्युपगम्य इदम् उच्यते। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुम् अर्हसि। अथ च इति अभ्युपगमार्थः। एनं प्रकृतम् आत्मानं नित्यजातं
लोकप्रसिद्धया प्रत्यनेकशरीरोत्पत्तिः जात इति मन्यसे तथा प्रतितत्तद्विनाशं नित्यं वा मन्यसे मृतं मृतो मृत इति तथापि तथा भावे अपि आत्मनि त्वं महाबाहो न एवं शोचितुम् अर्हसि। जन्मवतो जन्म नाशवतो नाशः च इत्येतावश्यं भावनाविति। तथा च सति जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुम् अर्हसि। जातस्य हि लब्धजन्मनः ध्रुवः अव्यभिचारी मृत्युः मरणं ध्रुवं जन्म मृतस्य च तस्माद् अपरिहार्यः अयं जन्म मरणलक्षणः अर्थः। तस्मिन् अपरिहार्ये अर्थे न त्वं शोचितुम् अर्हसि। कार्यकरणसङ्घातात्मकान्यपि भूतान्युद्दिश्य शोको न युक्तः कर्तुं यतः अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना। अव्यक्तादीनि अव्यक्तम् अदर्शनम् अनुपलब्धिः आदिः येषां भूतानां पुत्रमित्रादि कार्यकरणसङ्घातात्मकानां तानि अव्यक्तादीनि भूतानि प्राग् उत्पत्तेः उत्पन्नानि च प्राङ्मरणात् व्यक्तमध्यानि अव्यक्तनिधनानि एव पुनः अव्यक्तम् अदर्शनं निधनं मरणं येषां तानि अव्यक्तनिधनानि। मरणाद् ऊर्ध्वम् अपि अव्यक्तताम् एव प्रतिपद्यन्ते इति अर्थः। तथा च उक्तम् अदर्शनाद् आपतितः पुनश्चादर्शनं गतः नासौ तव न तस्य त्वं वृथा का परिदेवना इति। तत्र का परिदेवना को वा प्रलापः अदृष्ट दृष्ट प्रनष्ट भ्रांति भूतेषु भूतेषु इति अर्थः। दुर्विज्ञोऽयं प्रकृत आत्मा किं त्वाम् एव एकम् उपालभे साधारणे भ्रान्तिनिमित्ते। कथं दुर्विज्ञेयः अयम् आत्मा इति अत आह। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् आश्चर्यम् अदृष्टपूर्वम् अद्भुतम् अकस्मात् दृश्यमानं तेन तुल्यम् आश्चर्यवत् आश्चर्यम् इव एनम् आत्मानं पश्यति कश्चित्। आश्चर्यवत् एनं वदति तथा एव च अन्यः आश्चर्यवच्च एनम् अन्यः शृणोति श्रुत्वा दृष्ट्वा उक्त्वा अपि एनम् आत्मानं वेद न च एव कश्चित्। अथवा यः अयम् आत्मानं पश्यति स आश्चर्यतुल्यः यो वदति यश्च शृणोति सः अनेकसहस्रेषु कश्चिद् एव भवति। अतो दुर्बोध आत्मा इति अभिप्रायः। अथ इदानीं प्रकरणार्थम् उपसंवरन् ब्रूते देही नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि। देही शरीरी नित्यं सर्वदा सर्वावस्थासु अवध्यः निरवयवत्वान् नित्यत्वाच्च तत्र अवध्यः अयं देहे शरीरे सर्वस्य सर्वगतत्वास्थावरादिषु स्थितः अपि सर्वस्य प्राणिजातस्य देहे वध्यमाने अपि अयं देही न वध्यः यस्मात् तस्मात् भीष्मादीनि सर्वाणि भूतानि उद्दिश्य न त्वं शोचितुम् अर्हसि। इह परमार्थतत्वापेक्षायां शोको मोहो वा न संभवति इति उक्तम्। न केवलं परमार्थतत्वापेक्षायाम् एव किन्तु स्वधर्मम् अपि चावेक्ष्य
न विकम्पितुम् अर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते स्वधर्मम् अपि स्वो धर्मः क्षत्रियस्य युद्धं तम् अपि अवेक्ष्य त्वं न विकम्पितुं प्रचलितुं नार्हसि क्षत्रियस्य स्वाभाविकात् धर्मात् आत्मस्वाभाव्यादि स्वाभाव्यात् इति अभिप्रायः तच्च युद्धं पृथिवीजयद्वारेण धर्मार्थं प्रजारक्षणार्थं च इति धर्मादनपेतं परं धर्म्यम् तस्मात् धर्म्यात् युद्धात् श्रेयः अन्यत् क्षत्रियस्य न विद्यते हि यस्मात् कुतः च तत् युद्धं कर्तव्यम् इति उच्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् यदृच्छया च अप्रार्थिततया उपपन्नम् आगतं स्वर्गद्वारम् अपावृतम् उद्घाटितं ये एतद् ईदृशं युद्धं लभन्ते क्षत्रियाः हे पार्थ किन्न सुखिनः ते एवं कर्तव्यता प्राप्तम् अपि अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अथ चेत्त्वम् इमं धर्म्यं धर्मादनपेतं विहितं संग्रामं युद्धं न करिष्यसि चेत् ततः तत् अकरणात् स्वधर्मं कीर्तिं च महादेवादिसमागमनिमित्तां हित्वा केवलं पापम् अवाप्स्यसि न केवलं स्वधर्मकीर्तिपरित्यागः अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते अकीर्तिं चापि युद्धे भूतानि कथयिष्यन्ति ते तव अव्ययां दीर्घकालाम् धर्मात्मा शूर इति एवम् आदिभिः गुणैः सम्भावितस्य च अकीर्तिः मरणात् अतिरिच्यते सम्भावितस्य च अकीर्तेः वरं मरणम् इति अर्थः किञ्च भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् भयात् कर्णादिभ्यः रणात् युद्धात् उपरतं निवृत्तं मंस्यन्ते चिन्तयिष्यन्ति न कृपया इति त्वां महारथाः दुर्योधनप्रभृतयः येषां च त्वं दुर्योधनादीनां बहुमतो बहुभिः गुणैः युक्तः इत्येवं मतः बहुमतः भूत्वा पुनः यास्यसि लाघवं लघुभावम् किञ्च अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अवाच्यवादान् अवक्तव्यवादांश्च बहून् अनेक प्रकारान् वदिष्यन्ति तव अहिताः शत्रवः निन्दन्तः कुत्सयन्तः तव त्वदीयं सामर्थ्यं निवातकवचादि युद्धनिमित्तम् ततः तस्मात् निन्दाप्राप्तेः दुःखात् दुःखतरं नु किम् ततः कष्टतरं दुःखं न अस्ति इति अर्थः युद्धे पुनः क्रियमाणे कर्णादिभिः हतो वा प्राप्स्यसे स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः हतो वा प्राप्स्यसि स्वर्गं हतः सन् स्वर्गं प्राप्स्यसि जित्वा वा कर्णादीन् शूरान् भोक्ष्यसे महीम् उभयतापि तव लाभ एव इति अभिप्रायः यत एवं तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः जेष्यामि शत्रून् मरिष्यामि वा इति निश्चयं कृत्वा इति अर्थः तत्र युद्धं स्वधर्म इत्येवं युद्धमानस्य उपदेशम् इमं शृणु
सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि। सुखदुःखे समे तुल्ये कृत्वा रागद्वेषौ अपि अकृत्वा इति एतत्। तथा लाभालाभौ जयाजयौ च समौ कृत्वा ततो युद्धाय युज्यस्व घटस्व। न एवं युद्धं कुर्वन् पापम् अवाप्स्यसि इत्येष उपदेशः प्रासङ्गिकः। शोकमोह अपनयनाय लौकिको न्यायः स्वधर्मम् अपि च आवेक्ष्य इत्यादैः श्लोकैः उक्तः, न तु तात्पर्येण। परमार्थदर्शनम् इह प्रकृतम्, तच्च उक्तम् उपसंह्रियते एषा ते अभिहिता इति शास्त्रविषयविभागप्रदर्शनाय। इह हि प्रदर्शिते पुनः शास्त्रविषयविभागे उपरिष्टात् ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम् इति निष्ठाद्वयविषयं शास्त्रं सुखं प्रवर्तिष्यते। श्रोतारश्च विषयविभागेन सुखं ग्रहीष्यन्ति इति अत आह। एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। एषा ते तुभ्यम् अभिहिता उक्ता सांख्ये परमार्थवस्तु विवेकविषये बुद्धिः ज्ञानं साक्षात् शोकमोहादि संसारहेतुदोषनिवृत्तिकारणम्। योगे तु तत्प्राप्त्युपाये निस्संगतया द्वन्द्वग्रहणपूर्वकम् ईश्वराराधनार्थे कर्मयोगे कर्म अनुष्ठाने समाधियोगे च इमाम् अनन्तरम् एव उच्यमानां बुद्धिं शृणु। ताञ्च बुद्धिं स्तौति प्ररोचनार्थम्। बुद्ध्या यया योगविषयया युक्तः हे पार्थ कर्मबन्धं कर्म एव धर्म अधर्माख्यो बन्धः कर्मबन्धः तं प्रहास्यसि। ईश्वर प्रसाद निमित्त ज्ञान प्राप्त्यैव इति अभिप्रायः। किंच अन्यत् नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। न इह मोक्षमार्गे कर्मयोगे अभिक्रमनाशः। अभिक्रमणम् अभिक्रमः प्रारम्भः तस्य नाशः न अस्ति यथा कृष्यादेः। योगविषये प्रारम्भस्य न अनैकान्तिकफलत्वम् इति अर्थः। किंच नापि चिकित्सावत् प्रत्यवायः विद्यते भवति, किन्तु स्वल्पम् अपि अस्य धर्मस्य योगधर्मस्य अनुष्ठितं त्रायते रक्षति महतः भयात् संसारभयात् जन्म मरणादि लक्षणात्। येयं सांख्ये बुद्धिः उक्ता योगे च वक्ष्यमाणलक्षणा सा। व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा यनन्ताश्च बुद्ध्यो व्यवसायिनाम्। व्यवसायात्मिका निश्चयस्वभावा एका एव बुद्धिः इतर विपरीत बुद्धिशाखा भेदस्य बाधिका सम्यक् प्रमाणजनितत्वात् इह श्रेयो मार्गे हे कुरुनन्दन। याः पुनः इतरा विपरीतबुद्धयः यासां शाखाभेदप्रचारवशात् अनन्तः अपारः अनुपरतः संसारो नित्यप्रततो विस्तीर्णो भवति, प्रमाणजनित विवेकबुद्धिनिमित्तवशाच्च उपरतासु अनन्तभेदबुद्धिषु संसारः अपि उपरमते। ता बुद्धयः बहुशाखाः बह्व्यः शाखाः यासां ताः बहुशाखाः बहुभेदा इत्येतत्। प्रतिशाखाभेदेन हि अनन्ताश्च बुद्धयः केषाम् अव्यवसायिनां प्रमाणजनित विवेकबुद्धिरहितानाम् इति अर्थः। येषां व्यवसायात्मका बुद्धिः नास्ति ते
यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः। याम् इमां वक्ष्यमाणां पुष्पितां पुष्पित इव वृक्षः शोभमानां श्रूयमाणरमणीयां वाचं वाक्यलक्षणां प्रवदन्ति के अविपश्चितः अमेधसः अविवेकिन इत्यर्थः। वेदवादरताः बह्वर्थवाद फलसाधन प्रकाशकेषु वेदवाक्येषु रताः हे पार्थ न अन्यत् स्वर्गपश्वादि फलसाधनेभ्यः कर्मभ्यः अस्ति इति एवं वादिनः वदनशीलाः। ते च कामात्मानः स्वर्गपरा जन्मकर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति। कामात्मानः कामस्वभावाः कामपरा इत्यर्थः। स्वर्गपराः स्वर्गः परः पुरुषार्थः येषां ते स्वर्गपराः स्वर्गप्रधानाः। जन्म कर्म फलप्रदां कर्मणः फलं कर्मफलं जन्म एव कर्मफलं जन्म कर्मफलं तत् प्रददाति इति जन्म कर्म फलप्रदा तां वाचं प्रवदन्ति इति अनुषज्यते। क्रियाविशेषबहुलां क्रियाणां विशेषाः क्रियाविशेषाः ते बहुला यस्यां वाचि तां स्वर्गपशुपुत्राद्यर्थः यया वाचा बाहुल्येन प्रकाश्यन्ते। भोगैश्वर्यगतिं प्रति भोगश्च ऐश्वर्यं च भोगैश्वर्यै तयोः गतिः प्राप्तिः भोगैश्वर्यगतिः। तां प्रति साधनभूताः ये क्रियाविशेषाः तद्बहुलां तां वाचं प्रवदन्तः मूढाः संसारे परिवर्तन्ते इति अभिप्रायः। तेषाञ्च भोगैश्वर्यप्रसक्तानां तया परुतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। भोगैश्वर्यप्रसक्तानां भोगः कर्तव्यः ऐश्वर्यं च इति भोगैश्वर्ययोः एव प्रणयवतां तत् आत्मभूतानां तया क्रियाविशेषबहुलया वाचा अपरुतचेतसाम् आच्छादित विवेकप्रज्ञानां व्यवसायात्मिका सांख्ये योगे वा बुद्धिः समाधौ समाधीयते। अस्मिन् पुरुष उपभोगाय सर्वम् इति समाधिः अंतःकरणं बुद्धिः तस्मिन् समाधौ न विधीयते न भवति इत्यर्थः। ये एवं विवेकबुद्धिरहिताः तेषां कामात्मनां यत् फलं तत् आह। त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्। त्रैगुण्यविषयाः त्रैगुण्यं संसारो विषयः प्रकाशयितव्यः येषां ते वेदाः त्रैगुण्यविषयाः। त्वं तु निस्त्रैगुण्यो भव अर्जुन निष्कामो भव इत्यर्थः। निर्द्वन्द्वः सुखदुःखहेतु सप्रतिपक्षौ पदार्थौ द्वन्द्वशब्दवाच्यौ ततः निर्गतः निर्द्वन्द्वो भव। नित्यसत्त्वस्थः सदा सत्त्वगुणाश्रितो भव। तथा निर्योगक्षेमः अनुपात्तस्य उपादानं योगः उपात्तस्य रक्षणं क्षेमः। योगक्षेमप्रधानस्य श्रेयसि प्रवृत्तिः दुष्करा इति अतः निर्योगक्षेमः भव। आत्मवान् अप्रमत्तश्च भव। एष तव उपदेशः स्वधर्मम् अनुतिष्ठतः। सर्वेषु वेदोक्तेषु कर्मसु यानि उक्तानि अनन्तानि फलानि तानि न अपेक्षन्ते चेत् किमर्थं तानि ईश्वराय इति अनुष्ठीयन्ते इति उच्यते। शृणु। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके
तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। यथा लोके कूपतडाग आदि अनेकस्मिन् उदपाने परिच्छिन्न उदके यावान् यावत् परिमाणः स्नानपानादिः अर्थः फलं प्रयोजनं स सर्वः अर्थः सर्वतः संप्लुतोदके अपि यः अर्थः तावान् एव सम्पद्यते तत्र अन्तर्भवति इति अर्थः। एवं तावान् तावत् परिमाण एव सम्पद्यते सर्वेषु वेदेषु वेदोक्तेषु कर्मसु यः अर्थः यत् कर्मफलं सः अर्थः ब्राह्मणस्य सन्न्यासिनः परमार्थतत्त्वं विजानतः यः अर्थः यत् विज्ञानफलं सर्वतः संप्लुतोदकस्थानीयं तस्मिन् तावान् एव सम्पद्यते तत्र एव अंतर्भवति इति अर्थः। यथा कृताय विजिताय आधरेयाः संयन्ति एवमेनं सर्वं तद् अभिसम्मयति यत् किञ्चित् प्रजाः साधु कुर्वन्ति यस्तद्वेद यत्स वेद इति श्रुतेः सर्वकर्माखिलम् इति च वक्ष्यति। तस्मात् प्राक् ज्ञाननिष्ठाधिकार प्राप्तेः कर्मणि अधिकृतेन कूपतडागादि अर्थस्थानीयम् अपि कर्म कर्तव्यम्। तव च कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते संगोस्त्वकर्मणि। कर्मणि एव अधिकारः न ज्ञाननिष्ठायां ते तव। तत्र च कर्म कुर्वतः मा फलेषु अधिकारः अस्तु। कर्म फलतृष्णा मा भूत् कदाचन कस्याञ्चिद् अपि अवस्थायाम् इत्यर्थः। यदा कर्मफले तृष्णा ते स्यात् तदा कर्मफलप्राप्तेः हेतुः स्याः एवं मा कर्मफलहेतुः भूः। यदा हि कर्मफलतृष्णा प्रयुक्तः कर्मणि प्रवर्तते तदा कर्मफलस्यैव जन्मनो हेतुर्भवेत्। यदि कर्मफलं नेष्यते किं कर्मणा दुःखरूपेण इति मा ते तव संगः अस्तु अकर्मणि अकरणे प्रीतिः मा भूत्। यदि कर्मफलप्रयुक्तेन न कर्तव्यं कर्म कथन्तर्हि कर्तव्यम् इति उच्यते। योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते। योगस्थः सन् कुरु कर्माणि केवलम् ईश्वरार्थम् तत्र अपि ईश्वरो मे तुष्यतु इति संगं त्यक्त्वा धनञ्जय। फलतृष्णाशून्येन क्रियमाणे कर्मणि सत्त्वशुद्धिजा ज्ञानप्राप्तिलक्षणा सिद्धिः तद्विपर्ययजा असिद्धिः तयोः सिद्ध्यसिद्ध्योः अपि समः तुल्यः भूत्वा कुरु कर्माणि। कः असौ योगः यत्रस्थः कुरु इति उक्तम् इदम् एव तत् सिद्ध्यसिद्ध्योः समत्वं योगः उच्यते। यत् पुनः समत्वबुद्धियुक्तम् ईश्वर आराधनार्थं कर्म उक्तम्। एतस्मात् कर्मणः दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय। बुद्धौ शरणमन्विच्छ कृपणाः फलहेतवः। दूरेण अति विप्रकर्षेण अत्यन्तम् एव हि अवरम् अधमम् निकृष्टं कर्म फलार्थिना क्रियमाणं बुद्धियोगात् समत्वबुद्धियुक्तात् कर्मणः जन्म मरणादिहेतुत्वात्। हे धनञ्जय यत एवं ततः योगविषयायां बुद्धौ तत्परिपाकजायां वा सांख्यबुद्धौ शरणम् आश्रयम् अभयप्राप्तिकारणम् अन्विच्छ प्रार्थयस्व परमार्थज्ञानशरणो भव इति अर्थः। यतः अवरं कर्म कुर्वाणाः कृपणाः दीनाः फलहेतवः फलतृष्णा प्रयुक्ताः सन्तः। यो वा एतद् अक्षरं
गार्ग्य विदित्वा स्माल्लोकात् प्रैति स कृपणः इति श्रुतेः। समत्व बुद्धियुक्तः सन् स्वधर्मम् अनुतिष्ठन् यत् फलं प्राप्नोति तच्छृणु। बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम्। बुद्धियुक्तः कर्म समत्व विषयया बुद्ध्या युक्तः बुद्धियुक्तः सः जहाति परित्यजति इह अस्मिन् लोके उभे सुकृत दुष्कृते पुण्यपापे सत्वशुद्धि ज्ञान प्राप्ति द्वारेण यतः तस्मात् समत्व बुद्धि योगाय युज्यस्व घटस्व। योगो हि कर्मसु कौशलम्। स्वधर्माख्येषु कर्मसु वर्तमानस्य या सिद्धि असिद्ध्योः समत्व बुद्धिः ईश्वरार्पित चेतस्तया तत् कौशलं कुशलभावः। तद्धि कौशलं यत् बंधन स्वभावानि अपि कर्माणि समत्वबुद्ध्या स्वभावात् निवर्तन्ते। तस्मात् समत्वबुद्धियुक्तः भव त्वम्। यस्मात् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ताः पदं गच्छन्त्यनामयम्। कर्मजं फलं त्यक्त्वा इति व्यवहितेन संबंधः। इष्टानिष्टदेह प्राप्तिः कर्मजं फलं कर्मभ्यो जातं बुद्धियुक्ताः समत्वबुद्धियुक्ताः सन्तः हि यस्मात् फलं त्यक्त्वा परित्यज्य मनीषिणः ज्ञानिनो भूत्वा जन्मबन्ध विनिर्मुक्ताः। जन्म एव बन्धः जन्मबन्धः तेन विनिर्मुक्ताः जीवन्तः एव जन्मबन्धात् विनिर्मुक्ताः सन्तः पदं परमं विष्णोः मोक्षाख्यं गच्छन्ति अनामयं सर्व उपद्रवरहितम् इति अर्थः। अथवा बुद्धियोगा धनंजय इति आरभ्य परमार्थ दर्शन लक्षणैव सर्वतः संप्लुतोदकस्थानीया कर्मयोगज सत्वशुद्धि जनिता बुद्धिर्दर्शिता साक्षात् सुकृत दुष्कृत प्रहाणादि हेतुत्व श्रवणात्। योगानुष्ठान जनित सत्वशुद्धिजा बुद्धिः कदा प्राप्स्यते इति। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। यदा यस्मिन् काले ते तव मोहकलिलं मोहात्मकम् अविवेकरूपं कालुष्यं येन आत्मानात्मविवेकबोधं कलुषीकृत्य विषयं प्रत्यन्तःकरणं प्रवर्तते तत् तव बुद्धिः व्यतितरिष्यति व्यतिक्रमिष्यति अतिशुद्धभावम् आपत्स्यते इत्यर्थः। तदा तस्मिन् काले गन्तासि प्राप्स्यसि निर्वेदं वैराग्यं श्रोतव्यस्य श्रुतस्य च। तदा श्रोतव्यं श्रुतं च ते निष्फलं प्रतिभाति इति अभिप्रायः। मोहकलिलात्यद्वारेण लब्धात्म विवेकज प्रज्ञः कदा कर्मयोगजं फलं परमार्थयोगम् अवाप्स्यामि इति चेत् तत् शृणु। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिः तदा योगम् अवाप्स्यसि। श्रुति विप्रतिपन्ना अनेक साध्य साधन संबंध प्रकाशन श्रुतिभिः श्रवणैः प्रवृत्ति निवृत्ति लक्षणैः विप्रतिपन्ना नाना प्रतिपन्ना विक्षिप्ता सती ते तव बुद्धिः यदा यस्मिन् काले स्थास्यति स्थिरीभूता भविष्यति निश्चला विक्षेपचलनवर्जिता सती समाधौ समाधीयते चित्तम् अस्मिन् इति समाधिः आत्मा तस्मिन् आत्मने इति एतत्। अचला तत्र अपि विकल्पवर्जिता इत्येतत्। बुद्धिः अन्तःकरणम् तदा तस्मिन् काले योगम् अवाप्स्यसि विवेकप्रज्ञां समाधिं प्राप्स्यसि।
प्रश्नबीजं प्रतिलभ्य अर्जुन उवाच लब्धसमाधिप्रज्ञस्य लक्षणबुभुत्सया। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव। स्थितधीः किं प्रभाषेत किमासीत व्रजेत किम्। स्थिता प्रतिष्ठिता अहम् अस्मि परं ब्रह्म इति प्रज्ञा यस्य सः स्थितप्रज्ञः। तस्य स्थितप्रज्ञस्य का भाषा किं भाषणं वचनं कथम् असौ परैः भाष्यते समाधिस्तस्य समाधौ स्थितस्य हे केशव। स्थितधीः स्थितप्रज्ञः स्वयं वा किं प्रभाषेत किम् आसीत व्रजेत किम् आसनं व्रजनं वा तस्य कथम् इत्यर्थः। स्थितप्रज्ञस्य लक्षणम् अनेन श्लोकेन पृच्छ्यते। यो ह्यादित एव सन्न्यस्य कर्माणि ज्ञानयोगनिष्ठायां प्रवृत्तः यश्च कर्मयोगेन तयोः प्रजहाति इति आरभ्य अध्यायपरिसमाप्तेः स्थितप्रज्ञलक्षणं साधनं च उपदिश्यते। सर्वत्र एव हि अध्यात्मशास्त्रे कृतार्थलक्षणानि यानि तानि एव साधनानि उपदिश्यन्ते यज्ञसाध्यत्वात्। यानि यज्ञसाध्यानि साधनानि लक्षणानि च भवन्ति तानि श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। प्रजहाति प्रकर्षेण जहाति परित्यजति यदा यस्मिन् काले सर्वान् समस्तान् कामान् इच्छाभेदान् हे पार्थ मनोगतान् मनसि प्रविष्टान् हृदि प्रविष्टान् सर्वकर्म परित्यागे तुष्टिकारणाभावात् शरीरधारणनिमित्तशेषे च सति उन्मत्तप्रमत्तस्य इव प्रवृत्तिः प्राप्ता इति अत उच्यते। आत्मनि एव प्रत्यग आत्मस्वरूपे एव आत्मना स्वेन एव बाह्य लाभ निरपेक्षः तुष्टः परमार्थदर्शन अमृतरसलाभेन अन्यस्माद् अलं प्रत्ययवान् स्थितप्रज्ञः स्थिता प्रतिष्ठिता आत्मानात्म विवेकजा प्रज्ञा यस्य सः स्थितप्रज्ञः विद्वान् तदा उच्यते। त्यक्त पुत्रवित्त लोकैषणः सन्न्यासी आत्माराम आत्मक्रीडः स्थितप्रज्ञ इति अर्थः। किंच दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। दुःखेषु आध्यात्मिकादिषु प्राप्तेषु न उद्विग्नं न प्रक्षुभितं दुःखप्राप्तौ मनो यस्य सः अयम् अनुद्विग्नमनाः। तथा सुखेषु प्राप्तेषु विगता स्पृहा तृष्णा यस्य न अग्निरिव इंधनादि आधाने सुखान्यनु विवर्धते स विगतस्पृहः। वीतरागभयक्रोधः रागश्च भयञ्च क्रोधश्च वीता विगता यस्मात् स वीतरागभयक्रोधः। स्थितधीः स्थितप्रज्ञो मुनिः सन्न्यासी तदा उच्यते। किंच यः सर्वत्रानभिस्नेहस्तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यः मुनिः सर्वत्र देह जीवितादिषु अपि अभिस्नेहवर्जितः तत्तत्प्राप्य शुभाशुभं तत्तत् शुभम् अशुभं वा लब्ध्वा न अभिनन्दति न द्वेष्टि शुभं प्राप्य न तुष्यति न रुष्यति अशुभं च प्राप्य न द्वेष्टि इति अर्थः। तस्य एवं हर्षविषादवर्जितस्य विवेकजा प्रज्ञा प्रतिष्ठिता भवति। किंच यदा संवरते चायं कूर्मोऽङ्गानीव सर्वशः
इन्द्रियाणेन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। यदा संवरते सम्यग् उपसंवरते च अयं ज्ञाननिष्ठायां प्रवृत्तो यतिः कूर्मः अंगानि इव। यथा कूर्मः भयात् स्वानि अंगानि उपसंवरति सर्वतः एवं ज्ञाननिष्ठः इन्द्रियाणि इन्द्रियार्थेभ्यः सर्वविषयेभ्यः उपसंवरते। तस्य प्रज्ञा प्रतिष्ठिता इति उक्तार्थं वाक्यम्। तत्र विषयान् अनाहर्तः आतुरस्य अपि इन्द्रियाणि कूर्माङ्गानि इव संव्रियन्ते, न तु तद्विषयो रागः स कथं संव्रियते इति उच्यते। विषया विनिवर्तन्ते निराहारस्य देहिनः, रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यद्यपि विषयाः विषयोपलक्षितानि विषयशब्दवाच्यानि इन्द्रियाणि निराहारस्य अनार्यमाणविषयस्य कष्टे तपसि स्थितस्य मूर्खस्य अपि विनिवर्तन्ते, देहिनो देहवतः रसवर्जं रसो रागो विषयेषु यः तं वर्जयित्वा। रसशब्दो रागे प्रसिद्धः, स्वरसेन प्रवृत्तः रसिकः रसज्ञः इत्यादि दर्शनात्। सः अपि रसो रञ्जनारूपः सूक्ष्मः अस्य यतेः परं परमार्थतत्त्वं ब्रह्म दृष्ट्वा उपलभ्य अहमेव तत् इति वर्तमानस्य निवर्तते, निर्बीजं विषयविज्ञानं सम्पद्यते इति अर्थः। न असति सम्यक् दर्शने रसस्य उच्छेदः। तस्मात् सम्यक् दर्शनात्मिकायाः प्रज्ञायाः स्थैर्यं कर्तव्यम् इति अभिप्रायः। सम्यक् दर्शनलक्षणप्रज्ञास्थैर्यं चिकीर्षता आदौ इन्द्रियाणि स्ववशे स्थापयितव्यानि, यस्मात् तद् अनवस्थापने दोषम् आह। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। यततः प्रयत्नं कुर्वतः हि यस्मात् कौन्तेय पुरुषस्य विपश्चितः मेधाविनः अपि इति व्यवहितेन सम्बन्धः। इन्द्रियाणि प्रमाथीनि प्रमथनशीलानि विषयाभिमुखं हि पुरुषं विक्षोभयन्ति आकुलीकुर्वन्ति। आकुलीकृत्य च हरन्ति प्रसभं प्रसह्य प्रकाशम् एव पश्यतो विवेकविज्ञानयुक्तं मनः। यतः तस्मात् तानि सर्वाणि संयम्य युक्त आसीत मत्परः, वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। तानि सर्वाणि संयम्य संयमनं वशीकरणं कृत्वा युक्तः समाहितः सन् आसीत मत्परः, अहं वासुदेवः सर्वप्रत्यग् आत्मा परः यस्य स मत्परः, न अन्यः अहं तस्मात् इति आसीत इत्यर्थः। एवम् आसीनस्य यतेः वशे हि यस्य इन्द्रियाणि वर्तन्ते अभ्यासबलात् तस्य प्रज्ञा प्रतिष्ठिता। अथ इदानीं पराभविष्यतः सर्वान् अर्थमूलम् इदम् उच्यते। ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते, सङ्गात् सञ्जायते कामः, कामात् क्रोधोऽभिजायते। ध्यायतः चिन्तयतः विषयान् शब्दादीन् विषयविशेषान् आलोचयतः पुंसः पुरुषस्य संगः आसक्तिः प्रीतिः तेषु विषयेषु उपजायते उत्पद्यते। संगात् प्रीतेः संजायते समुत्पद्यते कामः तृष्णा। कामात् कुतश्चित् प्रतिहतात् क्रोधः अभिजायते। क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति।
क्रोधात् भवति सम्मोहः अविवेकः कार्याकार्यविषयः। क्रुद्धो हि सम्मूढः सन् गुरुम् अपि आक्रोशति। सम्मोहात् स्मृतिविभ्रमः शास्त्राचार्य उपदेशाहित संस्कारजनितायाः स्मृतेः स्यात् विभ्रमो भ्रंशः स्मृति उत्पत्तिनिमित्तप्राप्तौ अनुत्पत्तिः। ततः स्मृतिभ्रंशात् बुद्धेः नाशः। कार्य अकार्य विषय विवेका योग्यता अंतःकरणस्य बुद्धेः नाश उच्यते। बुद्धिनाशात् प्रणश्यति तावदेव हि पुरुषः यावद् अंतःकरणं तदीयं कार्याकार्य विषय विवेक योग्यम्। तद् अयोग्यत्वे नष्ट एव पुरुषो भवति। अतः तस्य अंतःकरणस्य बुद्धेः नाशात् प्रणश्यति पुरुषार्थ अयोग्यो भवति इति अर्थः। सर्वान् अर्थस्य मूलम् उक्तं विषय अभिध्यानम्। अथ इदानीं मोक्षकारणम् इदम् उच्यते। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति। रागद्वेषवियुक्तैः रागश्च द्वेषश्च रागद्वेषौ तत्पुरस्सरा हि इन्द्रियाणां प्रवृत्तिः स्वाभाविकी। तत्र यो मुमुक्षुः भवति सः ताभ्यां वियुक्तैः श्रोत्रादिभिः इन्द्रियैः विषयान् अवर्जनीयान् चरन् उपलभमानः आत्मवश्यैः आत्मनः वश्यानि वशीभूतानि इन्द्रियाणि तैः आत्मवश्यैः विधेयात्मा इच्छातः। विधेयः आत्मा अंतःकरणं यस्य सः अयं प्रसादम् अधिगच्छति। प्रसादः प्रसन्नता स्वास्थ्यम्। प्रसादे सति किं स्यात् इति उच्यते। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। प्रसादे सर्वदुःखानाम् आध्यात्मिकादीनां हानिः विनाशः अस्य यतेः उपजायते। किंच प्रसन्नचेतसः स्वस्थान्तःकरणस्य हि यस्मात् आशु शीघ्रं बुद्धिः पर्यवतिष्ठते आकाशम् इव परिसमन्तात् अवतिष्ठते आत्मस्वरूपेण एव निश्चली भवति इति अर्थः। एवं प्रसन्नचेतसः अवस्थितबुद्धेः कृतकृत्यता यतः तस्मात् रागद्वेषवियुक्तैः इन्द्रियैः शास्त्र अविरुद्धेषु अवर्जनीयेषु युक्तः समाचरेत् इति वाक्यार्थः। सा इयं प्रसन्नता स्तूयते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिः अशान्तस्य कुतः सुखम्। न अस्ति न विद्यते न भवति इत्यर्थः। बुद्धिः आत्मस्वरूप विषया अयुक्तस्य असमाहित अंतःकरणस्य। न च अस्ति अयुक्तस्य भावना आत्मज्ञान अभिनिवेशः तथा न च अस्ति अभावयतः आत्मज्ञान अभिनिवेशम् अकुर्वतः शान्तिः उपशमः। अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि विषय सेवा तृष्णातः निवृत्तिः या तत्सुखं न विषय विषया तृष्णा दुःखमेव हि सः। न तृष्णायां सत्यां सुखस्य गन्धमात्रम् अपि उपपद्यते इत्यर्थः। अयुक्तस्य कस्माद् बुद्धिः न अस्ति इति उच्यते। इन्द्रियाणां विचरतां यन्मनो न विधीयते तदस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि। इन्द्रियाणां हि यस्मात् चरतां स्वस्वविषयेषु प्रवर्तमानानां यत् मनः अनुविधीयते अनुप्रवर्तते तत् इन्द्रियविषयविकल्पनेन प्रवृत्तं मनः अस्य यतेः हरति प्रज्ञाम् आत्मानात्मविवेकजां नाशयति।
कथं वायुः नावम् इव अम्बसि उदके जिगमिषतां मार्गाद् उद्धृत्य उन्मार्गे यथा वायुः नावं प्रवर्तयति एवम् आत्मविषयां प्रज्ञां हृत्वा मनो विषयविषयां करोति। यततो हि इति उपन्यस्तस्य अर्थस्य अनेकधा उपपत्तिम् उक्त्वा तं च अर्थम् उपपाद्य उपसंहरति। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणेन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। इन्द्रियाणां प्रवृत्तौ दोष उपपादितो यस्मात् तस्मात् यस्य यतेः हे महाबाहो निगृहीतानि सर्वशः सर्वप्रकारैः मानसादिभेदैः इन्द्रियाणि इन्द्रियार्थेभ्यः शब्दादिभ्यः तस्य प्रज्ञा प्रतिष्ठिता। योऽयं लौकिको वैदिकश्च व्यवहारः स उत्पन्नविवेकज्ञानस्य स्थितप्रज्ञस्य अविद्याकार्यत्वात् अविद्यानिवृत्तौ निवर्तते। अविद्यायाश्च विद्याविरोधात् निवृत्तिः इति एतम् अर्थं स्फुटीकुर्वन् आह। या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। या निशा रात्रिः सर्वपदार्थानाम् अविवेककरी तमस्वभावत्वात् सर्वभूतानां सर्वेषां भूतानां किन्तत् परमार्थतत्त्वं स्थितप्रज्ञस्य विषयः। यथा नक्तं चराणाम् अहरेव सदन्येषां निशा भवति तद्वत् नक्तञ्चरस्थानीयानाम् अज्ञानां सर्वभूतानां निशा इव निशा परमार्थतत्त्वम् अगोचरत्वाद् बुद्धीनाम् तस्यां परमार्थतत्त्वलक्षणायाम् अज्ञाननिद्रायाः प्रबुद्धो जागर्ति संयमी संयमवान् जितेन्द्रियो योगी इति अर्थः। यस्यां ग्राह्यग्राहकभेदलक्षणायाम् अविद्यानिशायां प्रसुप्तानि एव भूतानि जागृति इति उच्यन्ते। यस्यां निशायां प्रसुप्ता इव स्वप्नदृशः सा निशा अविद्यारूपत्वात् परमार्थतत्त्वं पश्यतो मुनेः। अतः कर्माणि अविद्यावस्थायाम् एव चोद्यन्ते न विद्याव्यवस्थायाम्। विद्यायां हि सत्याम् उदिते सवितरी शार्वरम् इव तमः प्रणाशम् उपगच्छति अविद्या। प्राक् विद्योत्पत्तेः अविद्या प्रमाणबुद्ध्या गृह्यमाणा क्रियकारकफलभेदरूपा सती सर्वकर्महेतुत्वं प्रतिपद्यते। न अप्रमाणबुद्ध्या गृह्यमाणायाः कर्महेतुत्व उपपत्तिः प्रमाणभूतेन वेदेन मम चोदितं कर्तव्यं कर्म इति हि कर्मणि कर्ता प्रवर्तते। न अविद्यामात्रम् इदं सर्वं निशा इव इति। यस्य पुनः निशा इव अविद्यामात्रम् इदं सर्वं भेदजातम् इति ज्ञानं तस्य आत्मज्ञस्य सर्वकर्मसन्न्यासे एव अधिकारो न प्रवृत्तौ। तथा च दर्शयिष्यति तद्बुद्धयस्तदात्मानः इत्यादिना ज्ञाननिष्ठायाम् एव तस्य अधिकारम्। तत्र अपि प्रवर्तकप्रमाण अभावे प्रवृत्ति अनुपपत्तिः इति चेत् न स्वात्मविषयत्वाद् आत्मविज्ञानस्य। न हि आत्मनः स्वात्मनि प्रवर्तकप्रमाण अपेक्षता आत्मत्वाद् एव। तत् अन्तत्वाच्च सर्वप्रमाणानां प्रमाणत्वस्य। न हि आत्मस्वरूप अधिगमे सति पुनः प्रमाणप्रमेयव्यवहारः सम्भवति। प्रमातृत्वं हि आत्मनः निवर्तयति अन्त्यं प्रमाणम्। निवर्तयद् एव च अप्रमाणी भवति।
स्वप्नकालप्रमाणम् इव प्रबोधे। लोके च वस्त्वधिगमे प्रवृत्तिहेतुत्वाद् अदर्शनात् प्रमाणस्य। तस्मात् न आत्मविदः कर्मणि अधिकार इति सिद्धम्। विदुषः त्यक्त्यैषणस्य स्थितप्रज्ञस्य यतेः एव मोक्षप्राप्तिः, न तु असन्न्यासिनः कामकामिनः इति एतम् अर्थं दृष्टान्तेन प्रतिपादयिष्यन् आह। आपूर्यमाणम् अचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति यद्वत्, तद्वत् कामायं प्रविशन्ति सर्वे, स शान्तिमाप्नोति न कामकामी। आपूर्यमाणम् अद्भिः अचलप्रतिष्ठम्, अचलतया प्रतिष्ठा अवस्थिति यस्य तम् अचलप्रतिष्ठम् समुद्रम् आपः सर्वतो गताः प्रविशन्ति, स्वात्मस्थम् अविक्रियमेव सन्तम् यद्वत्, तद्वत् कामाः विषयसन्निधाः अपि सर्वतः इच्छाविशेषाः यं पुरुषं समुद्रम् इव आपः अविकुर्वन्तः प्रविशन्ति सर्वे आत्मनि एव प्रलीयन्ते, न स्वात्मवशं कुर्वन्ति, सः शान्तिं मोक्षम् आप्नोति। न इतरः कामकामी काम्यन्त इति कामाः विषयाः तान् कामयितुं शीलं यस्य सः कामकामी नैव प्राप्नोति इति अर्थः। यस्माद् एवं तस्मात् विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः, निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति। विहाय परित्यज्य कामान् यः सन्न्यासी पुमान् सर्वान् अशेषतः कार्त्स्न्येन चरति, जीवनमात्रचेष्टाशेषः पर्यटति इति अर्थः। निःस्पृहः शरीरजीवनमात्रे अपि निर्गता स्पृहा यस्य सः निःस्पृहः सन्। निर्ममः शरीरजीवनमात्राक्षिप्तपरिग्रहे अपि मम इदम् इत इति अभिनिवेशवर्जितः। निरहङ्कारः विद्यावत्वादी निमित्त आत्मसंभावनारहिता इत्येतत्। सः एवं भूतः स्थितप्रज्ञः ब्रह्मवित् शान्तिं सर्वसंसार दुःख उपरमलक्षणां निर्वाण आख्याम् अधिगच्छति, प्राप्नोति, ब्रह्मभूतो भवति इति अर्थः। सैषा ज्ञाननिष्ठा स्तूयते, एषा ब्राह्मी स्थितिः पार्थ, नैनां प्राप्य विमुह्यति, स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। इति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। एषा यथोक्ता ब्राह्मी ब्रह्मणि भवा इयं स्थितिः सर्वं कर्म सन्न्यस्य ब्रह्मरूपेण एव अवस्थानम् इत्येतत्। हे पार्थ, न एनां स्थितिं प्राप्य लब्ध्वा न विमुह्यति, न मोहं प्राप्नोति। स्थित्वा अस्यां स्थितौ ब्राह्म्यां यथोक्तायाम् अन्तकाले अपि अन्त्ये वयस्यपि ब्रह्मनिर्वाणं ब्रह्मनिर्वृतिं मोक्षं रुच्छति गच्छति। किमु वक्तव्यं ब्रह्मचर्याद् एव सन्न्यस्य यावज्जीवं यो ब्रह्मणि एव अवतिष्ठते स ब्रह्मनिर्वाणं रुच्छति इति। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीमद्भगवद्गीताभाष्ये द्वितीयोऽध्यायः।